नमस्तो सुमुहूर्तकाले सूर्यादिनमानग्रहाणामत्यन्त आलोकोलता नमस्कार्यान्मुर्यातु श्रीगणेशाय नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। रुद्रकण्ठे विष्णुवादिनः सत्यमाप सर्वा देवता भूर्भुवस्त्रागर्भिणवद्देव वर्तते। श्रीकारिकर ओंकार लगाई गंगे चमुने कृष्णे गोदावरी नर्मदे सिंधु कावेरी जले सन्निधं कुरु आयातु गणपति पूजार्थं विदक्षेकारकः सर्वतीर्थानावाह्य सर्वसोदरग्रह पूजा द्रव्याणि संप्रोक्ष्य। ओम नमः शिवाय। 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 रंगानमः रंडिकानमः सुवर्णानमः सुवर्णिकानमः विद्यानमः विद्यानिकानमः भवानिमः भवनिकानमः सर्वानिमः सर्वनिकानमः स्वलानिमः स्वरनिकानमः आत्मानिमः आत्मनिकानमः परमानिमः परमनिकानमः एकसोऽसुरेश्वर सर्वनिकानमः अमृतसिद्धावाहितः दैवशुद्धि पूजा वर्षोत्सवः पूजा भव संपन्ने नमस्कारयां कुर्यामः। उच्चिष्ठः श्रीदक्षिणकाली देवता ह्रीं बीजं ॐ शक्तिः ह्रीं कीलकं यभान्ये नमः ॐ भूतप्रेतपिशाचजारण्ये नमः वसुदेव विदायमास्त्यां धान्यः असो यस्ताम्रो अरुणमुदमभ्रस्तु मङ्गलः ये देवां भद्रा अभिनो दिक्षुस्ता सहस्रतो वैशाखेण धीमहि असव्यो वसत्पतिनीलग्रीवो विलोहितः तथैनं गोपादृशन्नदृशन्नदहार्यः तथैनं विश्वाभूतान् नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधो ये अस्य सत्त्वामोहन्तेभ्यो करं नमः प्रपञ्च धन्वनस्तमुभयोराग्नियोज्या याश्च देहस्तैशवः पराता भगवो वः वदत्यधनस्त्वं सहस्राक्षशते शुभे निशीर्यजिल्यानां मुखासिवो नः सुमना भव वेद्यन्धमुपपद्दिनो विसर्यो मह्यश्च वो नमो नमः कुलालेभ्यः ब्रह्मारेभ्यः स्वाहा। ॐ क्लीं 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 हुं हुं क्लीं क्लीं दक्षिणकालिके क्लीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्लीं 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 हुं हुं ह्रीं ह्रीं दक्षिणकालिके क्लीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्लीं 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 हुं हुं ह्रीं ह्रीं दक्षिणकालिके क्लीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्लीं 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 हुं हुं ह्रीं ह्रीं दक्षिणकालिके क्लीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ओम क्लीं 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 हुं हुं ह्रीं ह्रीं दक्षिणकालिके क्लीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ओम क्लीं ह्रीं श्री मूल प्रत्यक्ष చేయండి కొబ్బరికి దాంట్లో చెప్పండి భక్తహీనం క్రియాహీనో భక్తిహీనో పరమేశ్వర పరమేశ్వరి యత్పూజితో మయాదేవ పరిపూర్ణం తదస్తుతే అనయా జ్ఞాన ఆవాహనాది విద్యమానస్య కాళీ హవనప్రసాదఫలసిద్ధిరస్తిగ్రహం తస్మిన్తో మహాత్వం శ్రీ కాళీ హవన
అందరూ కూడా మన సాయి భవన్స్ వీరవాసులు సాయి భవన్స్ కాన్వెంట్ కాళ్ళ ముమ్మనేని